ओम छायामि छानं समर्पयामि आवाहयामि नवरत्नखचितदिव्यसिंहासनं समर्पयामि। ओम दीपज्योतिपरब्रह्मणे नमः पाद्यं समर्पयामि। ओम दीप शुद्ध आचमनीयं समर्पयामि। ओम दीपलक्ष्म्यै नमो नमः। स्नान आपो हिष्ठामयो भवस्तान उज्जैरधातन महेरणाय चक्षुषे योमस्य वतमोरसस्तस्य भाजयते हनः उषतीरव मातरः तस्मारङ्गमामवः यस्य क्षयाय जन्मः आपो भोजन्यथा जगः। दीपलक्ष्म्यै नमो नमः। दीपलक्ष्म्यै नमो नमः वस्त्रं समर्पयामि। ओम दीपलक्ष्म्यै नमो नमः यज्ञोपवीतं समर्पयामि। ओम दीपलक्ष्म्यै नमो नमः दानिలో చందనం ఉంటే చల్లమ్మ చందనం సమర్పయామి।